अध पार्वतीदेवी अष्टोत्तरशतनामावली ॐ पार्वत्यै नमः ॐ महादेव्यै नमः ॐ नमः ॐ सरस्वत्यै नमः ॐ चण्डिकायै नमः ॐ लोकजनन्यै नमः ॐ सर्वदेवाधिदेवतायै नमः ॐ गौर्यै नमः ॐ परमाये नमः ईशायै नमः ॐ नागेन्द्रतनयाय नमः ॐ सत्यै नमः ॐ ब्रह्मचारिण्यै नमः ॐ शर्वाण्यै नमः ॐ देवमात्रे नमः ॐ त्रिलोचन्यै नमः ॐ ब्रह्मण्यै नमः ॐ वैष्णव्यै नमः ॐ रौद्रै नमः ॐ कालरात्र्यै नमः ॐ तपस्विन्यै नमः ॐ शिवदूत्यै नमः ॐ विशालाक्षे नमः ॐ चामुण्डाय नमः ॐ विष्णुसहोदर्यै नमः ओम चित नम ओं चिन्मयाकारा नम ओं महिषासुरमर्धि नम ओं कायि नम ओं कालरूपा नम ओं गिरीजा नम ओं मेनकात्मे नम ओं भवान्ये नम ओं मातृकाय नम ओं श्रीमात्रे नम ओं महागौर्य नम ओं रे नम ओं शुचिस्मताये नम ओं ब्रह्मस्वरू्य नम ॐ राज्यलक्ष्म्यै नमः ॐ शिवप्रियाय नमः ॐ नारायण्ये नमः ॐ महाशक्त्यै नमः ॐ नवोढाय नमः ॐ भाग्यदायिन्ये नमः ॐ अन्नपूर्णाय नमः ॐ सदानन्दाय नमः ओम यौवनाय नम ओं मोहिन्े नम ओं अज्ञानशु नम ओं ज्ञानगम्याय नम ओं निम्स्वरूपिण्य नम ओं पुष्पाकारा नम ओं पुषार्थप्रदाये नम ஓம் மகாரூபாயை நம ஓம் மஹாரௌதிரை நம ஓம் காமா நம வாம நம வரதை நம ஓம் பயநாசி நம ஓம் வாங்க ஓம் வச்சை நமக்கு ஓம் வாரா நமக்கு ஓம் விஷ்வோஷிணை நம ஓம் வீ நம விஷாலா நம ஓம் குலசம்பி நமக்கு ஓம் ஆர்துதான் क्षायै नमः ॐ अम्बाये नमः ॐ निखिलयोगिन्ये नमः ॐ कमलाये नमः ॐ कमलाकराये नमः ॐ रक्तवर्णाये नमः ॐ कलानिधये नमः ॐ मधुप्रियाये नमः ॐ कल्याण्ये नमः ॐ करुणाय नमः ॐ जनस्थानाये नमः ॐ वीरपत्न्ये नमः ॐ विरूपाक्षे नमः ॐ वीराधिताये नमः ॐ हेमाभासायै नमः ॐ सृष्टिरूपायै नमः ॐ सृष्टिसंहारकारिण्ये नमः ॐ रञ्जनायै नमः ॐ यौवनाकाराय नमः ॐ परमेशप्रियायै नमः ॐ पराय नमः ॐ पुष्पिण्ये नमः ॐ सदा पुरस्थायिन्यै नमः ॐ तरोर्मूलतलङ्गताय नमः ॐ हरवाससमायुक्ताय नम्हा नमः ॐ मोक्षपरायणाय नमः ॐ धराधरभवाय नमः ॐ मुक्ताय नमः ॐ वरमन्त्राय नमः ॐ करप्रदाय नमः ॐ वाग्भव्यै नमः ॐ देव्यै नमः ॐ क्लिङ्कारिण्ये नमः ॐ संविदे नमः ॐ ईश्वर्यै नमः ॐ हरिङ्कारवीजाय नमः ॐ श्याभव्ये नमः ॐ प्रणवात्मिकायै नमः ॐ श्रीमहागौर्यै नमः ॐ शुभप्रदायै नमः इति श्रीपार्वतीदेवी अष्टोत्तरशतनामावलीसम्पूर्णम्